श्री परमात्मने नमः। तृतीयोऽध्यायः। अर्जुन उवाच। अर्जुन उवाच। ज्ञायसि चेत् कर्मणस्ते। ज्ञायसि चेत् कर्मणस्ते। मता बुद्धिर्जनार्दन। मता बुद्धिर्जनार्दन। किं कर्मणि घोरे माम्। किं कर्मणि घोरे माम्। नियोजयसि केशव। नियोजयसि केशव। व्यामिश्रेणेव वाक्येन। व्यामिश्रेणेव वाक्येन। बुद्धिं मोहयसीव मे। बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य। तदेकं वद निश्चित्य। येन श्रेयोऽहमाप्नुयाम्। येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच। श्रीभगवानुवाच। लोकेऽस्मिन् द्विविधा निष्ठा। लोकेऽस्मिन् द्विविधा निष्ठा। पुरा प्रोक्ता मया नघ। पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानाम्। ज्ञानयोगेन साङ्ख्यानाम्। कर्मयोगेन योगिनाम्। कर्मयोगेन योगिनाम्। न कर्मणा मनारम्भात्। न कर्मणा मनारम्भात्। नैष्कर्म्यं पुरुषोऽश्नुते। नैष्कर्म्यं पुरुषोऽश्नुते। न च सन्न्यसनादेव। न च सन्न्यसनादेव। सिद्धिं समधिगच्छति। सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि। न हि कश्चित् क्षणमपि। जातु तिष्ठत्य कर्म कृत्। जातु तिष्ठत्य कर्म कृत्। कार्यते ह्यवशः कर्म। कार्यते ह्यवशः कर्म। सर्वः प्रकृतिजैर्गुणैः। सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य। कर्मेन्द्रियाणि संयम्य। य आस्ते मनसा स्मरन्। य आस्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा। इन्द्रियार्थान् विमूढात्मा। मिथ्याचारः स उच्यते। मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा। यस्त्विन्द्रियाणि मनसा। नियम्यारभतेऽर्जुन। नियम्यारभतेऽर्जुन। कर्मेन्द्रियैः कर्मयोगम्। कर्मेन्द्रियैः कर्मयोगम्। असक्तः स विशिष्यते। असक्तः स विशिष्यते। नियतं कुरु कर्म त्वम्। नियतं कुरु कर्म त्वम्। कर्म ज्ञायो ह्य कर्मणः। कर्म ज्ञायो ह्य कर्मणः। शरीरयात्रापि च ते। शरीरयात्रापि च ते। न प्रसिद्धेद कर्मणः। न प्रसिद्धेद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र। यज्ञार्थात् कर्मणोऽन्यत्र। लोकोऽयं कर्म बन्धनः। लोकोऽयं कर्म बन्धनः। तदर्थं कर्म कौन्तेय। तदर्थं कर्म कौन्तेय। मुक्तसङ्गः समाचर। मुक्तसङ्गः समाचर। सह यज्ञाः प्रजाः सृष्ट्वा। सह यज्ञाः प्रजाः सृष्ट्वा। पुरोवाच प्रजापतिः। पुरोवाच प्रजापतिः।
प्रजापतिः अनेन प्रसविष्यध्वम् अनेन प्रसविष्यध्वम् एषवोऽस्त्विष्टकामधुक् एषवोऽस्त्विष्टकामधुक् देवान् भावयतानेन देवान् भावयतानेन ते देवा भावयन्तु वः ते देवा भावयन्तु वः परस्परं भावयन्तः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि वो देवा इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः दास्यन्ते यज्ञभाविताः तैर्दत्तान प्रदायैभ्यो तैर्दत्तान प्रदायैभ्यो यो भुङ्क्ते तेन एव सः यो भुङ्क्ते तेन एव सः यज्ञशिष्टाश्विनः सन्तो यज्ञशिष्टाश्विनः सन्तो मुच्यन्ते सर्वकिल्बिषैः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात् ये पचन्त्यात्मकारणात् अन्नाद् भवन्ति भूतानि अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः पर्जन्यादन्नसम्भवः यज्ञाद् भवति पर्जन्यो यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रम् एवं प्रवर्तितं चक्रम् नानुवर्तयति हयः नानुवर्तयति हयः अघायुरिन्द्रिया रामो अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न कृतेनेह कश्चन न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततम् तस्मादसक्तः सततम् कार्यं कर्म समाचर कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः आस्थिता जनकादयः लोकसङ्ग्रहमेवापि लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते
लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यम्। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किञ्चन। त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यम्। नानवाप्तमवाप्तव्यम्। वर्त एव च कर्मणि। वर्त एव च कर्मणि। यदि ह्यहं न वर्तेयम्। यदि ह्यहं न वर्तेयम्। जातु कर्मण्यतन्द्रितः। जातु कर्मण्यतन्द्रितः। मम वर्त्मानुवर्तन्ते। मम वर्त्मानुवर्तन्ते। मनुष्याः पार्थ सर्वशः। मनुष्याः पार्थ सर्वशः। उत्सीदेयुरिमे लोका। उत्सीदेयुरिमे लोका। न कुर्याम् कर्म चेदहम्। न कुर्याम् कर्म चेदहम्। शङ्करस्य च कर्ता स्याम्। शङ्करस्य च कर्ता स्याम्। उपहन्यामि माः प्रजाः। उपहन्यामि माः प्रजाः। सक्ताः कर्मण्य विद्वांसो। सक्ताः कर्मण्य विद्वांसो। यथा कुर्वन्ति भारत। यथा कुर्वन्ति भारत। कुर्याद् विद्वांस्तथा सक्तः। कुर्याद् विद्वांस्तथा सक्तः। चिकीर्षुर्लोकसङ्ग्रहम्। चिकीर्षुर्लोकसङ्ग्रहम्। न बुद्धिभेदं जनयेत्। न बुद्धिभेदं जनयेत्। अज्ञानां कर्मसङ्गिनाम्। अज्ञानां कर्मसङ्गिनाम्। जोषयेत् सर्वकर्माणि। जोषयेत् सर्वकर्माणि। विद्वान् युक्तः समाचरन्। विद्वान् युक्तः समाचरन्। प्रकृतेः क्रियमाणानि। प्रकृतेः क्रियमाणानि। गुणैः कर्माणि सर्वशः। गुणैः कर्माणि सर्वशः। अहङ्कार विमूढात्मा। अहङ्कार विमूढात्मा। कर्ताहमिति मन्यते। कर्ताहमिति मन्यते। तत्त्ववित् तु महाबाहो। तत्त्ववित्तु महाबाहो। गुणकर्म विभागयोः। गुणकर्म विभागयोः। गुणा गुणेषु वर्तन्त। गुणा गुणेषु वर्तन्त। इति मत्वा न सज्जते। इति मत्वा न सज्जते। प्रकृतेर्गुणसम्मूढाः। प्रकृतेर्गुणसम्मूढाः। सज्जन्ते गुणकर्मसु। सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान्। तान् कृत्स्नविदो मन्दान्। कृत्स्नभिन्न विचालयेत्। कृत्स्नभिन्न विचालयेत्। मयि सर्वाणि कर्माणि। मयि सर्वाणि कर्माणि। सन्न्यस्याध्यात्मचेतसा। सन्न्यस्याध्यात्मचेतसा। निराशीर्निर्ममो भूत्वा। निराशीर्निर्ममो भूत्वा। युध्यस्व विगतज्वरः। युध्यस्व विगतज्वरः। ये मे मतमिदं नित्यम्। ये मे मतमिदं नित्यम्। अनुतिष्ठन्ति मानवाः। अनुतिष्ठन्ति मानवाः। श्रद्धावन्तो न सूयन्तो। श्रद्धावन्तो न सूयन्तो। मुच्यन्ते तेऽपि कर्मभिः। मुच्यन्ते तेऽपि कर्मभिः। ये त्वे तदभ्यसूयन्तो। ये त्वे तदभ्यसूयन्तो। नानुतिष्ठन्ति मे मतम्। नानुतिष्ठन्ति मे मतम्। सर्वज्ञानविमूढांस्तान्। सर्वज्ञानविमूढांस्तान्। विद्धि नष्टान चेतसः। विद्धि नष्टान चेतसः। सदृशं चेष्टते स्वस्याः। सदृशं चेष्टते स्वस्याः। प्रकृतेर्ज्ञानवानपि। प्रकृ
प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात्स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयम् पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विध्येनमिह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात्त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनम् ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां
योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रीकृष्णार्जुन संवादे कर्मयोगो ना